ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टुज्यमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्थे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गाथापाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 10+ पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र अस्माभिः गर्ह गल्ह कुत्सायां बर्ह बल्ह प्राधान्ये वर्ह वल्ह परिभाषण हिंसाच्छादनेषु प्लिहगतौ वेहृजेहृबाहृ प्रयत्ने द्राहृनिद्राक्षये निक्षेपे अपि भवति सः धातुः। ततः काश्रुदीप्तौ ऊहवितर्के गाहुविलोढने इति एते धातवः पठिताः। गाहुविलोढने इत्यत्र ढोढे लोपः इति कश्चन विशेषः दृष्टः तत्र गाढः इत्यादीनां रूपाणां साधनाय। ततः पूर्वमपि अस्य अपेक्षा तत्र जघाढ् इत्यादि प्रयोगाणां सिद्ध्यर्थम् अस्माभिः अनुभूता। किञ्च तत्र गृहूधातुः गृहग्रहणे ग्रहणार्थकः धातुः यः 50-उत्तरशततमः धातुः अस्माभिः पठ्यमानः वर्तते तस्य धातोः तत्र लटः रूपम् अस्माभिः पठितम्। ग्रहणे तत्र गर्ह्यते गर्ह्यते इत्यादीनि रूपाणि लृटि जगृहे इति दृष्टं। ततः ऋदुपदेभ्यो लिटः कित्वं गुणात् पूर्वप्रतिषेधेन इति तत्र कित्वम् आदौ भवति गुणः न भवति इति कृत्वा तदेव जगृहे जगृहिषे जगृक्षे जगृढ्वे इत्यादीनि रूपाणि तत्र दृष्टानि। लटः लिटः च रूपाणि अस्माभिः अस्य गृहूधातोः साधितानि। इतः अग्रे अग्रिमलकारेषु यानि रूपाणि सन्ति तानि तु अस्माभिः साधनीयानि वर्तन्ते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं तत्र आसन्। जगृहिषे जगृक्षे इति अभ्यासे उरदत्वं हलादिशेषः जस्त्वम् इट् षत्वम् इडभावे तु ढत्व भष्भावकत्वषत्वानि ध्वनि जगृहित्वे इति सिद्धवत्कृत्य इडभावे आह जगृढ्वे इति हस्य ढः भष्भावष्टुत्वढलोपाः इति एतावन्ति रूपाणि तत्र अस्माभिः साधितानि। एतावांश्च व्याख्यायाः भागः गतपाठे पठितः एतावत्पर्यन्तः। इदानीम् अयं पाठः आसीत् 10+100तमः पाठः। अधुना तावत् भ्वादिप्रकरणस्यास्य अस्माकं क्रमे 11-तमः पाठः आरब्धः भवति। समीचीनं। तत्र गर्हिता गर्ढा इति रूपद्वयं मूले प्रदत्तं वर्तते। व्याख्याता कथयति गर्ढा इति कथयति इडभावे गुणेरपरत्वे ढत्व घत्व ढत्व ष्टुत्वढलोपः। ततः पूर्वम् इटपक्षे रूपाणि अपि वक्तव्यानि खलु। गर्हिता गर्हिता गर्हितारौ गर्हितारः गर्हितासे गर्हितासाथे गर्हिताध्वे गर्हिताहे गर्हितास्वहे गर्हितास्महे। तदभावपक्षे नाम इट् यस्मिन् पक्षे न भवति तत्र एवं रूपाणि गर्ढा गर्ढारौ गर्ढारः गर्ढासे गर्ढासाथे गर्ढाध्वे गर्ढाहे गर्ढास्वहे गर्ढास्महे इति एवं रूपाणि। तत्र प्रक्रिया स्मारिका एव। नाम गुणः भवति रवरत्वं भवति ढत्वं नाम होढः घत्वम् अर्थात् तत्र एकाचोपशो बष्झरन्तस्य ध्वोः ष्टुत्वम् अर्थात् ष्टुना ष्टुः लोपः ढोढे लोपः इत्यनेन ढकारलोपः भवति।
इति भावः। सम्यक्। इदानीम् अग्रे लृटः रूपद्वयं प्रदत्तं वर्तते। गर्हिषीष्ट घृक्षि नैव नैव गर्हिष्यते घर्क्ष्यते इति। तर्हि लिटः पक्षे कथं रूपाणि? गर्हिष्यते गर्हिष्येते गर्हिष्यन्ते गर्हिष्यसे गर्हिष्येथे गर्हिष्यथे गर्हिष्ये गर्हिष्यावहे गर्हिष्यामहे एवं। तदभावपक्षे एकं रूपं मूले प्रदत्तं वर्तते घर्क्ष्यते। कथं व्याख्यातः कथयति? गुणः, अर्थात् गृह्स्यते इति भवति खलु गुणः। गर्ह्स्यते रपरत्वं नाम रपरसन् परवर्तते। होढः गर्ढस्यते भष्भावः घर्ढस्यते ढस्य कः घर्क्स्यते षत्वं घर्क्ष्यते घर्क्ष्यते इति रूपं भवति इति भावः। तर्हि कथं रूपाणि? घर्क्ष्यते घर्क्ष्येते घर्क्ष्यन्ते घर्क्षसे घर्क्ष्येथे घर्क्ष्यद्धे घर्क्ष्ये घर्क्ष्यावहे घर्क्ष्यामहे इत्यादीनि रूपाणि भवन्ति। अग्रे लोट् लकारः भवति। तत्र तु इटः प्रसङ्गः नास्ति। अतः गर्हतां गर्हेतां गर्हन्तां गर्हस्व गर्हेतां गर्हध्वं गर्है गर्हावहै गर्हामहै इत्यादीनि रूपाणि भवन्ति। लिङ् अपि सार्वधातुकलकारः, अतः इटः प्रसङ्गः नास्ति। अतः गर्हेतां गर्हेयातां गर्हेरन् गर्हे नैव कथं रूपाणि? लि लोटः अनन्तरं लङ् लङ् क्षन्तव्यः, लङ् अस्ति खलु। अतः अगर्हता अगर्हेताम् अगर्हन्त अगर्हथाः अगर्हेताम् अगर्हध्वम् अगर्हे अगर्हे अगर्हावहि अगर्हामहि। तदनन्तरं लिङ्लकारः गर्हेत गर्हेयातां गर्हेरन् गर्हेथाः गर्हेयाथां गर्हेध्वं गर्हेय गर्हेवहि गर्हेमहि। इदानीम् अग्रे वर्तते आशीर्लिङ्लकारः। तत्र मूले गर्हिषीष्ट घृक्षीष्ट इति रूपद्वयम् उक्तं वर्तते। इटः पक्षे आदौ वयं रूपाणि वदामः। गर्हिषीष्ट गर्हिषीयास्तां गर्हिषीरन् गर्हिषीष्ठाः गर्हिषीयास्तां गर्हिषीध्वं गर्हिषीध्वम् गर्हिषीध्वम् इत्यपि गर्हिषीय गर्हिषीवहि गर्हिषीमहि। तदभावपक्षे घृक्षीष्ट घर्क्षीष्ट इति कथयति व्याख्याता आशीर्लिङ्गः सीयुटि इडभावे लिङ्सिचौ लिङ्स्यावात्मनेपदेषु इति कित्वात् गुणाभावे कित्वं भवति, अतः गुणः न भवति। हस्य ढः गर्ह सीष्ट गर्ह सीष्ट भष्भावः घर्हशीष्ट ढस्य कः नाम गर्ढशीष्ट इति भवति खलु। घर्कशीष्ट षत्वं घर्क सी इत्यस्य सकारस्य षत्वम् इति भावः। घर्कशीष्ट घर्क्षीष्ट इति भवति। तर्हि कथं रूपाणि? घर्क्षीष्ट घर्क्षीयास्तां घर्क्षीरन् घर्क्षीष्ठाः घर्क्षीयास्तां घर्क्षीध्वं घर्क्षीध्वं घर्क्षीय घर्क्षीवहि घर्क्षीमहि। सम्यक्। अग्रे कथयति तत्र लुङः कश्चन विशेषः अस्ति उच्यमानः। मूले व्याख्याता इङ्गितं करोति अगर्हिष्टे इति। मूले उक्तं लुङि अगर्हिष्टा नाम इटः पक्षे। तर्हि कथं रूपाणि? अगर्हिष्टा अगर्हिषाताम् अगर्हिषत अगर्हिष्ठाः अगर्हिषाथाम् अगर्हिध्वम् अगर्हिध्वम् अगर्हिषि अगर्हिष्वहि अगर्हिष्महि। समीचीनं। ततः अग्रे आम् लकारः भवति। अयमेव लुङ्लकारः भवति, परन्तु इडभावपक्षे अत्र चर्चा कर्तव्या वर्तते। व्याख्याता कथयति न मूले उच्यते इडभावे। ततः पूर्वं व्याख्यात्रा उक्तं सिचः इति गुणेरपरत्वे षत्वे रूपं तद्रूपाणि तानि रूपाणि अस्माभिः उक्तानि एतत् सम्बद्धानि। अस्तु, सूत्रमस्ति व्याख्याता इङ्गितं करोति शल इगुपधः सूत्रं वर्तते मूले शल इगुपधः दनिटः क्सः इति। एवं खलु। तत्र शलः इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तम्। इगुपधात् इदमपि पञ्चम्यन्तं भवति।
पञ्चम्येकवचनान्तं ततः अनिटः इति षष्ठ्यन्तं भवति। षष्ठीविभक्तेः एकवचनान्तं क्सः इति प्रथमान्तम्। तत्र प्रकृते धातोरेकाचो हलादेः क्रियासंविहारे यङ् इत्यतः यङ् इत्यनुवर्तते। च्लेः इत्यतः च्लेः सिच् इत्यतः च्लेः इत्यनुवर्तते। व्याख्याता कथयति शलन्त इति, सूत्रार्थः क्रियमाणः अस्ति खलु मूले शलन्त इति कथयति। धातोरेकाचो हलादेः इत्यतः अनुवृत्तधातुविशेषणत्वात् तदन्तविरचितभावः। सिचोपवादः क्सादेशः अदन्तः ककारः इति मूले सूत्रार्थः द्रष्टव्यः। इगुपधः यः शलन्तः कः धातुविशेषः, कीदृशः इगुपधः भवतु, किञ्च शल्प्रत्याहारस्थवर्णान्तः भवतु, किञ्च शलन्तः। तस्मात् अनिटः नाम अनिट् भवति सः, अनिडपि भवेत् सः धातुः। वयं च अनिट् पक्षे एव अत्र चर्चां कुर्वन्तः स्मः, यतोहि ऊदित अयं धातुः, अतः स्वरति सूति सूयति धूयोदितो वा इत्यनेन सूत्रेण वेट्त्वम् अस्य वर्तते वलाद्यार्धधातुके परतः। अतः इडभावपक्षे वयं चर्चां कुर्वन्तः स्मः। अतः अत्र अस्मिन् पक्षे अयं धातुः अनिडपि वर्तते। अतः विकरणप्रत्ययः भवति च्लि प्रत्ययः, तस्य स्थाने क्स इति आदेशः भवति। कः आदेशः? क्स। रूपं साध्यते अघृक्षता इति। व्याख्याता कथयति च्लेः क्सः, अर्थात् स्थितिः का भवति? गृह सिच ता क्षन्तव्यः, च्लि भवति। च्लेः अत्र क्स भवति। गृह क्स ता कथयति। तस्य कित्वात् ऋकारस्य न गुणः न भवति, तस्य कित्वं भवति। यतः क्स इति तस्य ककारः अनुबन्धः वर्तते, तस्य स इति अवशिष्यते। का स्थितिः जाता? गृह स त, सम्यक्। हस्य ढः होढः, गृढ स त, भष्भावः अर्थात् गकारस्य घकारः, घृढ स त, ढस्य कः, घृक् स त, आदेशप्रत्ययोः, घृक् ष त, अडागमः, अघृक्षा नैव अघृक्षता इति रूपं भवति। एवं खलु? अघृक्षता। समीचीनं। द्विवचने कश्चन विशेषः कथयति। अघृक्ष इति पूर्वपदेव भवति समग्रं, क्स इत्यादिकम्। अघृक्ष आताम् इति स्थिते आतोङितः इति इयादेशे प्राप्ते क्सस्य नाम सूत्रम् आरभ्यते द्विवचने। किमस्ति सूत्रं? क्सस्याचि साप्तमिकमिदं सूत्रं भवति। सम्यक्। अत्र क्सस्य इति षष्ठ्यन्तं भवति। क्स इति शब्दस्य षष्ठीविभक्तेः एकवचनान्तम् इदं पदं भवति। क्सस्य अचि, अचि इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक्। आहत्य द्वे पदे अस्मिन् सूत्रे भवतः व्याख्याता कथयति अचि इत्यस्य अङ्गाक्षिप्तप्रत्ययविशेषणत्वात् तदादिविधिः इति। घोर्लोपो लेटि वा इत्यतः लोप इत्यनुवर्तते, नाम तस्मात् सूत्रात् लोप इत्यनुवर्तते। एवं तदाह अजादावित्यादिना मूले सूत्रार्थः द्रष्टव्यः। अजादौ तङि नाम तादृशः तङ् यदि परतः भवति, यः अजादिः भवति, यथा आताम् इत्यत्र अजादिः तङ् वर्तते। कस्याम् अवस्थायाम्? अघृक्ष आताम् इत्यवस्थायाम्। क्सस्य लोपः स्यात्, क्स इत्यस्य लोप एव भवति। अलोन्त्यस्य कथयति व्याख्याता। अलोन्त्यस्य नाम अन्त्यस्य अकारस्य लोपः इति भावः, न तु समग्रस्य क्सस्य। एवं खलु? वस्तुतस्तु लुग्वा दुहुदिह, तत्र लुग्वा दुहुदिह लिह गुहामात्मनेपदे दन्त्ये इति उत्तरसूत्रात् आत्मनेपदे इत्यपकृष्य तद्विशेषणत्वात् अचीति तदादिविधिः, नाम उत्तरसूत्रात् तत्र आत्मनेपदे इति अपकृष्यते। कथयति तेन दृशेः क्सप्रत्यये तादृक्षाः इत्यादौ नायं लोपः। अजादौ तङीत्येव क्वचित् पाठो दृश्यते, नाम अजादौ तङि नाम एवं रीत्या सूत्रार्थः अत्र आत्मनेपदे इति अपकर्षणेन साधनीयः इति कथयति। सम्यक्। आं, तर्हि किमायातम्? अघृक्ष
आतां तर्हि अघृक्ष इत्यत्र यः अकारः वर्तते, क्ष इत्यस्य यः अकारः वर्तते, क्ष क्ष अघृक्ष इत्यत्र यः अन्ते अकारः वर्तते सः क्सस्य अकारः वर्तते खलु। सकारस्य तु षत्वं जातं वर्तते तत्र, अतः तस्य लोपः भवति। तदेव कथयति अग्रे, अघृक्ष आताम् इति स्थिते क्षाकारस्य लोपे अतः परत्वाभावात् आतोङ् इतः इति इयनेति भावः, अतः अघृक्षु आताम् अघृक्षाताम् इति रूपं भवति। अतः अघृक्षता अघृक्षातां बहुवचने अघृक्षन्त इति रूपं भवति। तत्र कथयति व्याख्याता, झस्य अजादित्वाभावात् तस्मिन् परे क्षस्य अकारलोपाभावात् अतः परत्वात् आत्मनेपदेशोऽनतः इति अदादेशो न, नाम अदादेशः अत्र न भवति। कृते तु झोन्तादेशे क्षस्य अकारलोपः पररूपं वा इति, नाम यदि झोन्तादेशः इति यदि उच्यते तर्हि क्षस्य अकारलोपः अथवा पररूपं वा अत्र कर्तुं शक्यते। अतः अघृक्षन्त इति रूपं भवति इति भावः बहुवचने। एवं खलु। इति युक्तिः दर्शिता, परन्तु अत्र एतानि रूपाणि तु प्रथमपुरुषस्य वर्तन्ते। मध्यमपुरुषे अघृक्षथाः अघृक्षाथाम् अघृक्षध्वम् अघृक्षि अघृक्षि, उत्तमपुरुषस्य एकवचने किम्, अघृक्षि अघृक्षावहि अघृक्षामहि। तदनन्तरं लृङ् लकारः अस्ति, तत्रापि विकल्पेन रूपद्वयं खलु। इटः पक्षे अगर्हिष्यत अगर्हिष्येताम् अगर्हिष्यन्त अगर्हिष्यथाः अगर्हिष्येथाम् अगर्हिष्यध्वम् अगर्हिष्ये अगर्हिष्यावहि अगर्हिष्यामहि। ततः इडभावपक्षे अघृक्ष्यत अघृक्ष्येताम् अघृक्ष्यन्त अघृक्षथाः अघृक्ष्येथाम् अघृक्ष्यध्वम् अघृक्ष्ये अघृक्ष्यावहि अघृक्ष्यामहि। एवञ्च इडभावपक्षे अपि लृङि रूपाणि अत्र ज्ञेयानि इति भावः। इति कश्चन विशेषः गृहधातोः सन्दर्भे अत्र अस्माभिः पठितः। अधुना 150-उत्तरशततमः धातुः अग्रे वर्तते। ग्लः च, नाम च अर्थात् ग्रहणार्थे अयमपि धातुः भवति इति भावः। एवं खलु। कथयति व्याख्याता, ग्लः चेति नाम ग्लः धातुरपि ग्रहणे वर्तते इत्यर्थः। अदुपदोऽयम्। अतः मूले एकं रूपं लटः प्रदत्तं वर्तते, ग्लहते। तर्हि लटि कथमत्र रूपाणि इति चेत्, आम्, ग्लहते ग्रहेते ग्लहन्ते ग्लहसे ग्रहेथे ग्लहध्वे ग्लहे ग्लहावहे ग्लहामहे। ततः अयं तु उदित् नास्ति, अतः इड्विकल्पविषयः अत्र नास्ति। ततः लिट्, जग्लहे जग्लहाते जग्लहिरे जग्लहिषे जग्लहाथे जग्लहिध्वे जग्लहिषे नैव जग्लहे जग्लहिवहे जग्लहिमहे। ततः लुट्, ग्लहिता ग्लहितारौ ग्लहितारः ग्लहितासे ग्लहितासाथे ग्लहिताध्वे ग्लहिताहे ग्लहितास्वहे ग्लहितास्महे। ततः लृट्, ग्लहिष्यते ग्लहिष्येते ग्लहिष्यन्ते ग्लहिष्यसे ग्लहिष्येथे ग्लहिष्यध्वे ग्लहिष्ये ग्लहिष्यावहे ग्लहिष्यामहे। ततः लोट्, ग्लहतां ग्लहेतां ग्लहन्तां ग्लहस्व ग्लहेथां ग्लहध्वं ग्लहै ग्लहावहै ग्लहामहै। तदनन्तरं लङ्, अग्लहता अग्लहेताम् अग्लहन्त अग्लहथाः अग्लहेथाम् अग्लहध्वम् अग्लहे अग्लहावहि अग्लहामहि। ततः विधिलिङ्गलकारः, ग्लहेत ग्लहेयातां ग्लहेरन् ग्लहेथाः ग्लहेयाथां ग्लहेध्वं ग्लहेय ग्लहेवहि ग्लहेमहि। ततः आशीलिङ्गलकारः, ग्लहिशीष्ट ग्लहिषीयास्तां ग्लहिषीरन् ग्लहिशीष्ठाः ग्लहिषीयास्थां ग्लहिषीध्वं ग्लहिषीध्वं ग्लहिषीय ग्लहिषीवहि ग्लहिषीमहि। लिटि अपि तत्र जग्लहिध्वे जग्लहिध्वे इति रूपद्वयं, विभाषेटः इत्यस्य प्रवृत्तिः। यदि हकारः इणि अन्तर्भवति अतः।
ततः लुङ् अग्लहिष्ट अग्लहिषाताम् अग्लहिषत अग्लहिष्ठाः अग्लहिषाथाम् अग्लहिध्वम् अग्लहिष्ठ्वम् अग्लहिषि अग्लहिष्वहि अग्लहिष्महि। ततः लृङ् अग्लहिष्यत अग्लहिष्येताम् अग्लहिष्यन्त अग्लहिष्यथाः अग्लहिष्येथाम् अग्लहिष्यध्वम् अग्लहिष्ये अग्लहिष्यावहि अग्लहिष्यामहि। समीचीनं। ततः अग्रे वर्तते धातुः घुषि कान्तिकरणे इति। व्याख्याता कथयति उदुपुधोऽयम् इति त्वान्नुं नश्चापदान्तस्य झलि इत्यनुस्वारः कथयति यै परकत्वाभावान्न परसवर्णः। यै परकत्वं नास्ति अतः परसवर्णत्वं न भवति इति भावः। तदाह घुंषते इति मूले अस्ति खलु घुंषते। तर्हि कथं तत्र अस्तु रूपाणि वदामः। अग्रे कथयति सेट् कोऽयं नाम सेट् कः वर्तते। अदुपधपक्षे तु घषते नाम अदुपधत्वं ये केचन अङ्गीकुर्वन्ति मूले उक्तं खलु केचन घष इति अदुपधः अदुपधं पठन्ति तत्र अनुस्वारः योजनीयः। जाघषे तत्र एवं रूपाणि भविष्यन्ति। ऊष्मान्तः आत्मनेपदिनः गतः। अस्तु अस्य रूपाणि आदौ वदामः। उभयपक्षे अपि नाम उदुपधपक्षे अपि अदुपधपक्षे अपि रूपाणि पश्यामः। तर्हि घुंषते कस्मिन् अर्थे कान्तिकरणे इत्येतस्मिन् अर्थे अयं धातुः वर्तते। घुंषते घुंषेते घुंषन्ते घुंषसे घुंषेथे घुंषध्वे घुंषे घुंषावहे घुंषामहे। सम्यक्। लिट् लिटि लिटः एकं रूपं मूले प्रदत्तं वर्तते जुघुंषे एवं खलु इदित्वा नुं भवति अतः अनुस्वारः श्रूयते। अस्तु जुघुंषे जुघुंषाते जुघुंषिरे जुघुंषिषे जुघुंषाथे जुघुंषिध्वे जुघुंषे जुघुंषिवहे जुघुंषिमहे। ततः अग्रे भवति लुट् घुंषिता घुंषितारौ घुंषितारः घुंषितासे घुंषितासाथे घुंषिताध्वे घुंषिताहे घुंषितास्वहे घुंषितास्महे। लृट् घुंशिष्यते घुंशिष्येते घुंशिष्यन्ते घुंशिष्यसे घुंशिष्येथे घुंशिष्यध्वे घुंशिष्ये घुंशिष्यावहे घुंशिष्यामहे। ततः लोट् घुंषतां घुंषेतां घुंषन्तां घुंषस्व घुंषेतां घुंषध्वं घुंषयि घुंषावहै घुंषामहै। ततः लङ् अघुंषता अघुंषेताम् अघुंषन्त अघुंषथाः अघुंषेथाम् अघुंषध्वम् अघुंषे अघुंषावहि अघुंषामहि। समीचीनं। तदनन्तरं लिङ् लिङ्लकारः घुंषेत घुंषेयातां घुंषेरन् घुंषेथाः घुंषेयाथां घुंषेध्वं घुंषेय घुंषेवहि घुंषेमहि। ततः अग्रे भवति लिट्लकारः क्षन्तव्यः लिङ्गतः खलु आशिलिङ्गकारः घुंशिशीष्ट घुंशिशीयास्तां घुंशिशीरन् घुंशिशीष्ठाः घुंशिशीयास्तां घुंशिशीध्वं घुंशिशीय घुंशिशीवहि घुंशिशीमहि। तदनन्तरं लुङ् अघुंशिष्ट अघुंशिषाताम् अघुंशिषत अघुंशिष्ठाः अघुंशिषाथाम् अघुंशिध्वम् अघुंशिषि अघुंशिष्वहि अघुंशिष्महि। तदनन्तरं लृङ्लकारः अघुंशिष्यत अघुंशिष्येताम् अघुंशिष्यत अघुंशिष्यथाः अघुंशिष्येथाम् अघुंशिष्यध्वम् अघुंशिष्ये अघुंशिष्यावहि अघुंशिष्यामहि। केचन घष एवं रूपेण अपि पठन्ति खलु। तत्र घषते घषेते घषन्ते घषसे घषेथे घषध्वे घषे घषावहे घषामहे। एवं कान्तिकरणम् इति अर्थः अस्ति खलु नाम तत्र भातेः दीप्तेः तत्र वृद्धिविशेषः। अतः मम मातृभाषा स्मर्यते पहाडीभाषायाम् अयं धातुः प्रयुज्यते। घषण इति वदन्ति। घष लोटि तु मध्यमपुरुषे एकवचने साक्षात् प्रयुज्यते घष
घर्षणं कुरु इति अर्थः। नाम तेन तत्र कान्तिः उत्पद्यते इति भावः। अस्तु, तर्हि घषते घषेते घषन्ते घषसे घषेते घषद्वे घषे घषावहे घषामहे। तदनन्तरं तत्र अग्रे भवति लिट्। जघषे जाघषाते जाघषिरे जाघषिषे जाघषिषे जाघषाथे जाघषिध्वे जाघषे जाघषिवहे जाघषिमहे। तदनन्तरं लुट्। घषिता घषितारौ घषितारः घषितासे घषितासाथे घषिताध्वे घषिताहे घषितास्वहे घषितास्महे। ततः लृट्। घषिष्यते घषिष्येते घषिष्यन्ते घषिष्यसे घषिष्येते घषिष्यध्वे घषिष्ये घषिष्यावहे घषिष्यामहे। ततः अग्रे वर्तते लोट्। सम्यक्। एवं घषतां घषेतां घषन्तां घषस्व घषेथां घषध्वं घषै घषावहै घषामहि। ततः लङ्। अघषत अघषेताम् अघषन्त अघषथाः अघषेथाम् अघषध्वम् अघषे अघषावहि अघषामहि। ततः विधिलिङ्लकारः। घषेत घषेयातां घषेरन् घषेथाः घषेयाथां घषेध्वं घषेय घषेवहि घषेमहि। तदनन्तरम् आशीलिङ्लकारः। घषिषीष्ट घषिषीयास्तां घषिषीरन् घषिषीष्ठाः घषिषीयास्तां घषिषीध्वं घषिषीय घषिषीवहि घषिषिमहि। ततः लुङ्। अघशिष्ट अघशिषाताम् अघशिषत अघशिष्ठाः अघशिषाथाम् अघशिध्वम् अघशिषि अघशिष्वहि अघशिष्महि। ततः लृङ्। अघशिष्यत अघशिष्येताम् अघशिष्यन्त अघशिष्यथाः अघशिष्येताम् अघशिष्यध्वम् अघशिष्ये अघशिष्यावहि अघशिष्यामहि। समीचीनं। ततः अग्रे तत्र किम् उक्तं व्याख्यात्र ऊष्मान्ताः आत्मनेपदिनः गताः। सम्यक्। कति आसन् एते? 50 आसन्। इदानीम् अग्रे कथयति अथार्हत्यन्ताः परस्मैपदिनः। सम्यक्। तर्हि पश्यन्तु, अधुना घुषिर इति वर्तते अविशब्दने। 53,600 धातुः। अर्ह इति धातुः क्व पठितः अग्रे पश्यामः। अर्हत्यन्ताः इति खलु कथयति। अर्हपूजायाम् एवं खलु। 44,700 धातुः अर्हपूजायां। सम्यक्। अयम् अस्माकं सविधे अधुना यः धातुः आरभ्यते सः वर्तते घुषिर। सः वर्तते त्रिपञ्चाशदुत्तरषट्शततमः धातुः। सम्यक्। आहत्य 87 धातवः अग्रे अस्माभिः पठनीयाः वर्तन्ते इत्यस्ति विशेषः। अस्तु। यद्यपि गणनया कोऽपि विशेषः नास्ति, मया परिगणनं यत् कृतं, परन्तु बुद्धौ एकं लक्ष्यं भवति। एतावन्तः धातवः इतः अग्रे अस्माभिः पठनीयाः वर्तन्ते इति। व्याख्याता कथयति ऊष्मान्ताः इति शेषः। नाम एते अग्रे ऊष्मान्ताः वर्तन्ते। तत्र तुस ह्रस इत्यतः प्राक् शान्ताः, इतः पूर्वं शान्ताः वर्तन्ते। घुषिरिति मूले उच्यते खलु। घुषिर् अविशब्दने इर् इति, नाम इत संज्ञा वाच्या इत्यनेन अत्र इत संज्ञा भवति इर इत्येतस्य। अग्रे कथयति प्रतिज्ञानं। मूले उक्तं खलु विशब्दनं नाम अविशब्दने विशब्दनं प्रतिज्ञानं ततः अन्यस्मिन् अर्थे इत्येके। विशब्दनं प्रतिज्ञानं
एवं खलु एवं खलु तद्भिन्नार्थे इदं भवति। कथयति वेदाः प्रमाणम् इत्याद्यभ्युपगम्य इत्यर्थः। वेदाः प्रमाणम् इत्यादि अभ्युपगम्य इत्यर्थः। मूले उक्तं खलु किं विशब्दनं प्रतिज्ञानं ततः अस्मिन् अर्थे इत्येके ततः अन्यस्मिन् अर्थे इत्येके शब्दे इत्यन्ये पेठुः नाम अन्ये तु केचन अत्र शब्दार्थे अयं धातुः भवति इत्यपि पेठुः नाम पठितवन्तः। परन्तु व्याख्याता कथितवान् खलु वेदाः प्रमाणम् इत्यादि अभ्युपगमे इत्यर्थः नाम अस्मिन् अर्थे भवति नाम प्रतिज्ञानं। तर्हि विशब्दनं प्रतिज्ञानं भवति ततः अन्यस्मिन् अर्थे अयं भवति धातुः नाम तद् मनसि विचारं कृत्वा कथनम् अथवा घोषणं तादृशे अर्थे अयं धातुः भवति। व्याख्याता ततोऽन्यस्मिन् अर्थे विशब्दनात् अन्यत् अविशब्दनं तस्मिन् अर्थे। अपि च न तु अवेः शब्दनम् इति अर्थः ग्राह्यः अत्र इति मया उच्यमानं वर्तते। अविः नाम छागविशेषः तस्य शब्दनं तस्मिन् अर्थे अयं धातुः इति अर्थः तु न ग्राह्यः। इरित्वादं वा इति तद् अग्रे नाम लङि वक्ष्यते। आदौ अस्माभिः अत्र लटि लडादौ यानि रूपाणि भवन्ति तानि रूपाणि साधनीयानि। लटः एकं रूपं मूले प्रदत्तं वर्तते घोषति, अन्यानि रूपाणि अत्र वक्तव्यानि तानि च एवं घोषति घोषतः घोषन्ति घोषसि घोषतः घोषथ घोषामि घोषावः घोषामः। घुषिति अवशिष्यते खलु इर इति संज्ञावाच्या इत्यनेन इर इत्यस्य इति संज्ञायां। ततः लिटः एकं रूपं मूले प्रदत्तं वर्तते जुघोष, अन्यानि रूपाणि वयं वदामः। पुगन्तलघुपदगुणः अत्र भवति, द्विवचने बहुवचने तु न भवति, कित्वात् गुणाभावः। एवं जुघोष जुघुषतुः जुघुषुः जुघोषिथ जुघुषथुः जुघुष जुघोष जुघुषिव जुघुषिम। तदनन्तरं लुटः एकं रूपं मूले प्रदत्तं वर्तते घोषिता, घोषिता घोषितारौ घोषितारः घोषितासे घोषितासाथे घोषिताध्वे। ओ क्षन्तव्यः अधुना परस्मैपदे एव रूपाणि भविष्यन्ति। घोषिता घोषितारौ घोषितारः घोषितासि घोषितास्थः घोषितास्थ घोषितास्मि घोषितास्वः घोषितास्मः। तदनन्तरं लृट् घोषिष्यति घोषिष्यतः घोषिष्यन्ति घोषिष्यसि घोषिष्यथः घोषिष्यथ घोषिष्यामि घोषिष्यावः घोषिष्यामः। तदनन्तरम् अग्रे भवति लोट्लकारः घोषतु घोषतात् घोषतां घोषन्तु घोषघोषतात् घोषतं घोषत घोषाणि घोषाव घोषाणि खलु णत्वं भविष्यति घोषाणि घोषाव घोषामः। तदनन्तरं लङ् तत्र लङि अघोषत् अघोषताम् अघोषन् अघोषः अघोषतम् अघोषत अघोषम् अघोषाव अघोषाम। तदनन्तरं लिङ् घोषेत् घोष्येतां घोषेयुः घोषेः घोषेतं घोषेत घोषेयं घोषेव घोषेम। तदनन्तरं भवति आशिलिङ्लकारः घुष्यात् घुष्यास्तां घुष्यासु घुष्याः घुष्यास्तं घुष्यास्त घुष्यासं घुष्यास्व घुष्यास्म। समीचीनम्। ततः अग्रे लुङ्लकारः वर्तते तत्र स्मारयति इरित्वादं वा अघुषत् अघोषीत् नाम विकल्पेन भवति। व्याख्याता कथयति इरितो वा इत्यनेन इति शेषः नाम चिलेः अङ् विकल्पेन भवति। अघुषदिति कथयति अङित्वात् लघुपदगुणः अघोषीदिति अङभावे लघुपदगुणे इटः ईटि इति सिजलोपः हलन्त लक्षणवृद्धेः नेट् इति निषेधः। सम्यक्। अतः द्विविधानि रूपाणि। एषा व्यवस्था अस्माभिः पूर्वं पठिता वर्तते। अघुषत् अघुषाताम् अघूषन् एवं खलु अघुषः अघुषतम् अघुषत अघुषम् अघुषाव अघुषाम इति अङ् पक्षे रूपाणि। सिचः पक्षे
गुणादिकं भविष्यति। अघोषीत् अघोषिष्टाम् अघोषिषुः, अघोषीः अघोषिष्टम् अघोषिष्टा, अघोषिषम् अघोषिष्व अघोषिष्मा, एवं रूपाणि सिचः पक्षे अङ्गः पक्षे अपि उक्तान्येव। ततः अग्रे भवति लृङ् लकारः। तत्र अघोषिष्यत् अघोषिष्यताम् अघोषिष्यन्, अघोषिष्यः अघोषिष्यतम् अघोषिष्यत, अघोषिष्यम् अघोषिष्याव अघोषिष्याम, एवं रूपाणि लृङि भविष्यन्ति। अग्रे वर्तते अक्षुव्याप्तौ इति कथयति, एवं खलु। तत्र अग्रे कश्चन विशेषः उच्यमानः वर्तते। लडादिषु एव विशेषः वर्तते। व्याख्याता कथयति अक्षुधातुः ऊदित्वाद् वेट्कः, नाम वेट्कः भवति, विकल्पेन इडागमः भवति। समीचीनं। तत्र विशेषः उच्यते अक्षोऽन्यतरस्याम् इति सूत्रम्, एवं खलु। तत्र तार्तीकम् इदं सूत्रं भवति, नाम तृतीयाध्यायस्थं। तत्र अक्षः इति एकं पदं भवति, पञ्चम्यन्तं भवति अक्ष इत्येतस्य शब्दस्य। अन्यतरस्यामिति विभक्तिप्रतिरूपकम् अव्ययं विकल्पार्थपरकम्। आहत्य द्वे पदेऽस्मिन् सूत्रे भवतः सार्वधातुके यक् इत्येतस्मात् सार्वधातुके इत्यनुवर्तते। व्याख्याता कथयति अक्ष इति पञ्चमी, स्वादिभ्यः श्नुः इत्यतः श्नुरिति, कर्तरिषप् इत्यतः कर्तरीति, सार्वधातुके यक् इत्यतः सार्वधातुके इति चानुवर्तते, तदा अक्षो वेति। नाम सूत्रार्थः द्रष्टव्यः। अक्षो वा श्नुप्रत्ययः स्यात्, अक्ष इत्येतस्मात् श्नुप्रत्ययः विकल्पेन भवति कदा, कर्तृर्थे सार्वधातुके परे। पक्षे शप्, नाम पक्षे शप् प्रत्ययोऽपि भवति। यद्यपि स्वादिगणे श्नु इति विकरणप्रत्ययः भवति, परन्तु गणान्तरे नाम अत्र भुवादिप्रकरणे अपि अक्षधातोः श्नु इति विकरणप्रत्ययः विकल्पेन भवति। अतः श्नुप्रत्ययपक्षे अपि रूपाणि भविष्यन्ति, शप् प्रत्यय शप् विकरणप्रत्ययपक्षे अपि रूपाणि भविष्यन्ति। कदा? सार्वधातुके परे। अतः सार्वधातुकलकारस्य एव अयं विकल्पविषयः, यतोहि शप् अपि सार्वधातुकलकारे एव भवति। आर्धधातुकलकारेषु तु यथा यथं ते ते प्रत्ययाः अपवादप्रत्ययाः प्रवृत्ताः भविष्यन्ति इति भावः। समीचीनम्। अतः तत्र अस्मिन् पक्षे नाम श्नुप्रत्यये श्नु इति विकरणप्रत्ययपक्षे तत्र मूले रूपाणि प्रदत्तानि। अक्ष्णोति अक्ष्णुतः अक्ष्णुवन्ति। व्याख्याता कथयति तिपि श्नुः तस्य पित्वेन ङित्वाभावात्, एवं खलु। तिपि श्नुः भवति तस्य पित्वेन ङित्वाभावात्। पित्वेन वा शित्वेन वा, शित्वेन इति वक्तव्यं खलु। श्नुः पित् नास्ति, पित् तु तिप् अस्ति, श्नुः तु शित् वर्तते। अतः तस्य अर्थात् श्नोः इति वक्तव्यं। शित्वेन ङित्वाभावात् सार्वधातुकारधातु एवमेवमेव। अस्तु अस्तु। पित्वेन अर्थात् तिपः पित्वेन। श्नु इत्येतस्य सार्वधातुकारधातुके व्यत्यनेन गुणः भवति इति भावः। सम्यगेव सम्यगेव। अतः किं जायते? अक्ष नोति, तदनन्तरं णत्वं भवति अट्कुवाङ् इत्यनेन। अक्ष्णोति इति भवति। द्विवचने अक्ष्णुतः कथयति तसः अपित्वेन ङित्वात् श्नोर्नगुणः, णत्वं तु भवति अक्ष्णुतः। तदनन्तरम् अक्ष्णुवन्ति कथयति ङित्वात् गुणाभावः उवङ्, अचिष्णुधातुपूर्वाङ्गयोर्यम् इत्यनेन उवङ् आदेशः भवति। अक्ष्णुवन्ति अक्ष्णुवन्ति इति रूपं भवति, एवं खलु। अग्रे कथयति व्याख्याता अक्ष्णोषि अक्ष्णुथः अक्ष्णुथ अक्ष्णोमि
अक्ष्णुवः अक्ष्णुमः इत्यादीनि रूपाणि श्नु प्रत्ययपक्षे भवन्ति। अक्षति इति मूले उक्तं खलु, अक्षति अक्षतः अक्षन्ति कथयति व्याख्याता, शप् पक्षे रूपं सम्यक्। अतः अक्षति अक्षतः अक्षन्ति, अक्षसि अक्षतः अक्षथा, अक्षामि अक्षावः अक्षामः, एवं शप् पक्षे रूपाणि भविष्यन्ति सम्यक्। अतः 18 रूपाणि शपः पक्षे। लिटः एकं रूपं प्रदत्तम् आनक्ष इति। तत्र अक्ष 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 अत आदेः अ अक्ष द्विहल् एषः धातुः सम्पद्यते इति कृत्वा तस्मान् नुड् द्विहलः इत्यनेन नुडागमः भवति, एवं खलु। अतः तत्र प्रथमपुरुषस्य एकवचने आनक्ष एवं रूपाणि समीचीनं। तत्र व्याख्याता कथयति णलि द्विहल्त्वात् नुट्, अतः आनक्ष आनक्षतुः आनक्षुः इति प्रथमपुरुषे रूपाणि भवन्ति। आनक्षिथ आनक्षथुः आनक्ष आनक्ष आनक्षिव आनक्षिम एवं रूपाणि सर्वाणि अपि अत्र भविष्यन्ति। परन्तु ऊदित् खलु अयं धातुः, अतः अस्य वेट्कत्वमपि स्मर्तव्यम्, एवं खलु। अतः तत्र व्याख्याता कथयति आनक्षिथ नाम ऊदित्वाद् इडपक्षे आह आनक्षिथ नाम आनक्षिथ इति भवति, एवं खलु। इडभावपक्षे आनष्ठ इति कथयति। कथम् आनष्ठ इति सिद्ध्यति कथयति आनक्षथ, एवं खलु। सिपः थ इति आदेशः भवति खलु। आनक्षथ इति स्थिते स्कोः संयोगाद्योरन्ते च इति कलोपः किमवशिष्यते आनशथ, थस्य ष्टुत्वेन ठः आनष्ठ इति रूपं भवति, समीचीनं। ततः द्विवचने तत्र आनक्षथुः आनक्ष पूर्वमुक्तमेव, आनक्ष आनक्षिव आनक्षिम इमानि रूपाणि अपि अत्र अवगन्तव्यानि, एवं खलु। तदनन्तरम् अग्रे लुटः क्रमः भवति। विकल्पेन रूपाणि नाम इडागमविकल्पः भवति, वयं जानीमः आर्धधातुकस्य। अतः प्रकृते इडागमपक्षे अक्षिता अक्षितारो अक्षितारः अक्षितासि अक्षितास्थः अक्षितास्थः अक्षितास्थ अक्षितास्मि अक्षितास्वः अक्षितास्मः इमानि रूपाणि। तदनन्तरम् इडभावपक्षे अष्टा इति रूपं दत्तमस्ति। व्याख्याता तत्र कथयन् अस्ति अष्टेति कथयति। लुटितासि इडभावपक्षे स्कोः संयोगाद्योरन्ते च इति कलोपे तकारस्य ष्टुत्वेन टः, एवं खलु। अतः अष्टा अष्टारो अष्टारः, एवं खलु। अपि च कस्मिन् अर्थे अयं धातुः अस्माभिः पठितः व्याप्तौ व्याप्त्यर्थे। अष्टा अष्टारो अष्टारः अष्टासि अष्टास्थः अष्टास्थ अष्टास्मि अष्टास्वः अष्टास्मः, एवं लुटि रूपाणि भविष्यन्ति। लृटि इटः पक्षे रूपं प्रदत्तं वर्तते अक्षिष्यति इति मूले, एवं खलु। अतः अक्षिष्यति अक्षिष्यतः अक्षिष्यन्ति अक्षिष्यसि अक्षिष्यथः अक्षिष्यथ अक्षिष्यामि अक्षिष्यावः अक्षिष्यामः, एवं रूपाणि समीचीनं। तदभावे रूपं प्रदत्तं रूपं भविष्यति अक्ष्यति, मूले उक्तम् अस्ति खलु। मूले उक्तं खलु स्कोः इति कलोपः षडोः कहसि इति अक्ष्यति। कथयति व्याख्याता अक्षस्यति इति स्थिते प्रक्रियां दर्शयति। स्कोः इति कलोपः षडोः कसि इति कथयति कात् परत्वात् सस्य षत्वञ्च, एवं खलु। अतः अक्ष्यति अक्ष्यतः अक्ष्यन्ति अक्ष्यसि अक्ष्यथः अक्ष्यथ अक्ष्यामि अक्ष्यावः अक्ष्यामः इति लृट् लकारस्य रूपाणि। अक्ष्णोतु इति अस्ति अग्रे। श्नु प्रत्ययपक्षे इदं वर्तते।
तर्हि अक्ष्णोतु, अक्ष्णुतात्, अक्ष्णुताम्, अक्ष्णुवन्तु इति प्रथमपुरुषस्य रूपाणि भवन्ति। मध्यमपुरुषस्य रूपं प्रदत्तं वर्तते मूले अक्ष्णुहि, एवं खलु। व्याख्याता कथयति संयोगपूर्वत्वात् उतश्च प्रत्ययात् संयोगपूर्वात् इति हेर्लुक्न, हेः लुक्न भवति। कथयति हेः अपित्वेन ङित्वात् श्नोर्न गुणः, एवं खलु। गुणः न भवति, अतः प्रकृते अक्ष्णुहि इति रूपं भवति। तर्हि तातनः पक्षे अक्ष्णुतात् इति व्याख्याता कथयति, द्विवचने कथयति अक्ष्णुतं, बहुवचने कथयति अक्ष्णुता। उत्तमपुरुषस्य एकवचने अक्ष्णवानि इति भवति। तन्मूलेपि प्रदत्तं वर्तते। व्याख्याता कथयति आटः पित्वेन ङित्वा भावान् न गुणनिषेधः, नाम गुणः भवत्येव, गुणनिषेधः न भवति, गुणे अवादेशः भवति। अक्षणो आनि, अक्षणव् आनि, अक्षणवानि इति रूपं भवति इति भावः। एवं खलु। अक्ष्णवाव, अक्ष्णवाम इति व्याख्यात्रा उत्तमपुरुषस्य अन्यद्रूपद्वयमपि उक्तम्। इदं तु श्नुपक्षे, एवं खलु। अयं विकल्पः केन अक्षोन्यतरस्याम् इत्यनेन। ततश्च शपि कथयति, शपि तु अक्षत् इत्यादि, नाम अक्षतु अक्षतात्, अक्षताम्, अक्षन्तु अक्षतात्, अक्षतम् अक्षत, अक्षाणि अक्षाव, अक्षाम, एवं रूपाणि। अग्रे आक्ष्णोत् कथयति लङस्तिप्, मूले अस्ति खलु आक्ष्णोत्। व्याख्याता कथयति लङस्तिप्, अग्रे श्नोर्गुणः आट् वृद्धिः, नाम रूपं सिद्धं भवति आक्ष्णोत् इति। अजादिः खलु धातुः, अतः आडजादीनाम् इत्यनेन आडागमः भवति, आटश्च इत्यनेन वृद्धिः भवति इति भावः। तदनन्तरं द्विवचनस्य रूपं व्याख्यात्रा प्रदत्तम् आक्ष्णुताम्, आक्ष्णुवन्। मध्यमपुरुषस्य रूपाणि कथयन् अस्ति आक्ष्णोः, आक्ष्णुतम्, आक्ष्णुता। सम्यक्। ततः आक्ष्णवम् इति लङः उत्तमपुरुषस्य एकवचनस्य रूपं वर्तते। व्याख्याता कथयति मिपः अम्, श्नोर्गुणः अवादेशः, आक्ष्णुव, आक्ष्णुम। द्विवचनस्य बहुवचनस्यापि रूपाणि एतेन उक्तानि। सम्यक्। अत्र शप्पक्षे अपि रूपाणि ज्ञातव्यानि, एवं खलु। शप्पक्षे आक्षत्, आक्षताम, आक्षन्, आक्षः, आक्षतम, आक्षत, आक्षम्, आक्षाव, आक्षाम। सम्यक्। इदानीमग्रे वर्तते विधिलिङ्लकारः। विधिलिङ्लकारे श्नुपक्षे अक्ष्णुयात् इति अस्ति खलु मूले। व्याख्याता कथयति अक्ष्णुयादिति विधिलिङ्गि यासुडो ङित्वात् श्नोर्नगुणः, एवं खलु। अतः गुणः न भवति, अक्ष्णुयात् इति भवति। द्विवचने अक्ष्णुयाताम् इति भवति, बहुवचने अक्ष्णुयुः इति भवति। बहुवचनस्य रूपं मूले प्रदत्तं वर्तते अक्ष्णुयुः। व्याख्यात्रापि उच्यमानं वर्तते अक्ष्णुयुः इति। कथयति लिङ्गस्सलोपोऽनन्त्यस्य इति सलोपे उस्यपदान्तात् इति पररूपमिति भावः। सम्यक्। मध्यमपुरुषस्य रूपाणि कथयति व्याख्याता अक्ष्णुयाः, अक्ष्णुयातम्, अक्ष्णुयात। उत्तमपुरुषस्यापि कथयति अक्ष्णुयाम्, अक्ष्णुयाव, अक्ष्णुयाम। अग्रे कथयति शप्पक्षे अक्षेत् इति इत्यादि, एवं खलु। अक्षेत्, अक्षेताम्, अक्षेयुः, अक्षेः, अक्षेतम्, अक्षेत, अक्षेयम्, अक्षेव, अक्षेम। समीचीनम्। ततः कथयति अक्ष्यात् मूले, तत्र आशीलिङ्लकारस्य रूपं कथयति अक्ष्यादिति। कथयति आशीलिङ्गे आर्धधातुकत्वान् नश्नुः नापि शपु, एवं खलु। अक्षयात्, अक्षयास्ताम्, अक्षयासुः, अक्षयाः, अक्षयास्तम्, अक्षयास्त, अक्षयासम्, अक्षयास्व, अक्षयास्म। इमानि एव रूपाणि। समीचीनं। ततः अग्रे भवति
लुङ् एवं खलु व्याख्याता कथयति लुङि सिचि विशेषमाः ऊदित्वाद् वेडिति ऊदित्वाद् वेट् तत्र इडपक्षे आह नेटि हलन्तलक्षणा वृद्धिर्न इत्यर्थः एवं खलु। अतः अस्मिन् पक्षे कथं रूपाणि तदेव आक्षीत् आक्षिष्टाम् आक्षिषु नाम अडागमः आटश्चति वृद्धिः आक्षिषुः आक्षिः आक्षिष्टम् आक्षिष्ट आक्षिषम् आक्षिष्व आक्षिष्म इडभावपक्षे आक्षीत् आष्टाम् आक्षुः आक्षिः आष्टम् आष्ट आक्ष्म आक्ष्व आक्ष्म एवं खलु तत् कथयिष्यति अग्रे कथयिष्यति। इदानीं सिद्धान्तचर्चा अपि अत्र वर्तते। व्याख्याता कथयति न च अभैत्सीत् इत्यादौ एकेन हलाव्यवधाने हलन्तलक्षणवृद्धेः चरितार्थत्वात् अत्र न तत्प्रसक्तिरिति शङ्क्यं रञ्जेः अराङ्क्षीत् इत्यत्र वृद्धिसिद्धये अनेकाल् व्यवधानेऽपि हलन्तलक्षणवृद्धिप्रवृत्तेर्भाष्यादौ प्रपञ्चितत्वादिति भावः। नाम प्रकृते हलन्तलक्षणवृद्धिः प्राप्ता भवति न प्राप्ता भवति इति न शङ्कनीयम् इति उच्यते। एवं खलु मा भवान् अक्षीदिति कथयति तत्र आटि सति हलन्तलक्षणवृद्धौ सत्यामसत्याञ्च रूपे भेदाभावात् मा भवान् इत्युपात्तं नाम यत्र आडागमः न भवति तदत्र गृहीतं मा भवान् अक्षीत् अक्षिष्टाम् अक्षिषुः मा भवन्तौ अक्षिष्टां मा भवन्तः अक्षिषुः एवं खलु। माङः यत्र प्रसङ्गः नास्ति तत्र तु रूपे भेदः एव न भवति तत्र वृद्धिः भवतु वा न भवतु इति रूपं तु एकमेव भविष्यति आक्षीष्ट इत्येव। परन्तु यत्र आडागमः न भवति तत्र रूपे भेदः वर्तते। एते च विचाराः पूर्वम् अस्माभिः श्रुताः खलु। अक्षिष्टाम् अक्षिषुः व्याख्याता कथयति अत्रापि मा इति सम्बध्यते नाम तदेव अक्षिष्टाम् अक्षिषुः इत्यत्रापि लुङि मा इति सम्बध्यते इति भावः। अग्रे कथयति इडभावेत्युति कथयति लुङस्तिपि अक्षस ईत् इति स्थिते इडभावात् नेट् इति निषेधः प्रसक्त्या अर्थात् निषेधस्य अप्रसक्त्या हलन्तलक्षणवृद्धौ स्कोः इति कलोपे षढोः इति कत्वेषत्वम् इति भावः। कथयति अत्र नेटि इति निषेधाभावेन हलन्तलक्षणवृद्धिर्निर्बाधः इति स्पष्टयितुमेव मेव इति कर्तव्यं तत्र मव इति जातं वर्तते। एवं खलु स्पष्टयितुमेव मा भवान् इत्यत्रापि उपात्तम् इति बोध्यम् इत्यत्र अपि उपात्तम् इति भावः। एवं खलु अतः मा भवान् इति अत्रापि उपात्तम् इति भावः। नाम इडभावपक्षे अपि उपात्तं तत्र मा भवान् मा भवान् आक्षीत् आष्टाम् आक्षूः अत्र तु वृद्धिः भविष्यत्येव इति भावः। एवं खलु अत्र नेट् इति निषेधस्य प्रसक्तिः न भवति इति भावः। अतः स्पष्टतार्थं मा भवान् आक्षीत् आष्टाम् आक्षुः इत्युक्तम् इति भावः। आष्टाम् इति कथयति द्विवचने अक्षसताम् इति स्थिते हलन्तलक्षणवृद्धौ झलो झलिति सिजलोपे स्कोः संयोगाद्योरन्तचिति कलोपे तकारस्य ष्टुत्वम् आष्टाम् इति भवति। एवं खलु आक्षुरिति कथयति अक्षस उस् इति स्थिते हलन्तलक्षणवृद्धौ स्कोः इति कलोपे शस्यकत्वे सस्य षत्वम् इति भावः। सम्यक् इति प्रथमपुरुषः। मध्यमपुरुषस्य रूपाणि कथयति आक्षीः आष्टम् आष्टा उत्तमपुरुषस्य च कथयति आक्षम् आक्ष्व आक्ष्मा समीचीनम्। एवञ्च अग्रे लृङ्लकारः अस्ति खलु तस्यापि रूपाणि व्याख्याता कथयन्नस्ति आक्षिष्यत् आक्षिष्यत् आक्षत् रूपद्वयं नाम तत्र इटः पक्षे एकानि रूपाणि भविष्यन्ति इडभावपक्षे अपराणि च रूपाणि भविष्यन्ति। अतः इटः पक्षे आक्षिष्यत् आक्षिष्यताम् आक्षिष्यन् आक्षिष्यः आक्षिष्यतम् आक्षिष्यत आक्षिष्यम् आक्षिष्याव आक्षिष्यामः एवं खलु। तदभावपक्षे व्याख्याता तत्र आक्षत् इति रूपं दत्तं वर्तते।
तथा चेत् आक्षत् आक्षताम् आक्षन् आक्ष्यः आक्षतम् आक्षत आक्ष्यम् आक्ष्याव आक्ष्यामः। एवं खलु। इट् पक्षे एकमेव रूपं दत्तवान् आक्षिष्यत् व्याख्याता, तत् परन्तु सर्वाणि रूपाणि वक्तव्यानि ज्ञेयानि। लृङि अपि 19 रूपाणि इति भावः। एवं खलु। इति कश्चन विशेषः अत्रत्यः भवति। इदानीम् अग्रे तत्र व्याख्याता कथयति तक्षु त्वक्षु इति मूले अस्ति खलु। तक्षु त्वक्षु तनूकरणे धातुद्वयमपि ऊदित् वर्तते। एवं खलु। आम्, अतः व्याख्याता कथयति स्थूलस्य काष्ठादेः कतिपय अवयव अपनयनेन सूक्ष्मीकरणं तनूकरणम् एवं खलु। काष्ठस्य अवयवानाम् अपाकरणं कृत्वा तत्र सूक्ष्मीकरणं क्रियते खलु तक्षकेण। अतः तस्मिन् अर्थे इदं धातुद्वयं भवति इति भावः। तनूकरणे शेषपूर्णेन सूत्रं व्याचष्टेन सूत्रं वर्तते तत्र अग्रे। अत्र अस्मिन् कश्चन विशेषः वर्तते। अत्रापि श्नुः अपेक्षितः विकल्पेन शब्विषये। अतः तत्र साक्षात् पूर्वं श्नुप्रत्ययविधायकं यत् सूत्रं पठितम् अक्षोन्यतरस्यां साक्षात् ततः अग्रिमम् एव इदं सूत्रं भवति। समीचीनं। तर्हि तत्र तनूकरणे तक्षः इति सूत्रं। तत्र तनूकरणे इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। तक्षः इति पञ्चम्यन्तं भवति। तक्ष इत्यस्य पञ्चमी विभक्तेः एकवचनं भवति। तत्र व्याख्याता कथयति शेषपूर्णेन सूत्रं व्याचष्टे श्नुः स्याद्वा शब्विषये इति। नाम तनूकरणार्थे तनूकरणार्थे विद्यमानः यः धातुः तस्मात् धातोः श्नुप्रत्ययः भवति शप्प्रत्ययस्य विषये। शप्प्रत्ययः यत्र भवति तत्र तत्र विकल्पेन कर्तृर्थे सार्वधातुके परे एव शप्प्रत्ययः भवति इति वयं जानीमः। अतः सार्वधातुकलकारे एव अयं श्नुप्रत्ययः पूर्वदेव सर्वमपि। एवं खलु कथयति व्याख्याता स्वादिभ्यः श्नुः इत्यतः श्नुरिति कर्तरिषप् इत्यतः कर्तरि इति सार्वधातुके यक् इत्यतः यक् इति च अनुवर्तते। सार्वधातुके यक् इत्यतः सार्वधातुके इति च यक् इति न सार्वधातुके इति। सूत्रार्थं कथयति तनूकरणे अर्थे विद्यमानात् तक्षधातोः श्नुः स्यात् कर्तृर्थे सार्वधातुके इति फलितं। नाम अयं सूत्रार्थः लभ्यते। सम्यक्। अग्रे कथयति न च तक्षुधातोस्तनूकरणार्थकत्वा अव्यभिचारात् श्नुविधौ तनूकरणग्रहणं व्यर्थम् इति वाच्यम्। एवं खलु। नाम तक्षुधातुः तनुकरणार्थे अस्ति एव खलु। तत्र कश्चन क्लेशः नास्ति खलु। अतः श्नुविधौ नाम अत्र विधायकमिदं यत् सूत्रं वर्तते तनूकरणे तक्षः तत्र नाम तनूकरणग्रहणं तनूकरणे तक्षः इति कुतः वक्तव्यं। साक्षात् तक्षः इत्येव उच्यताम् इति पूर्वपक्षिणः उच्यते। तथा न वाच्यम् इति तस्य कृते उच्यते। कुतः अतएव धातुपाठे अर्थनिर्देशस्य उपलक्षणत्वावगमात्। अतएव धातुपाठे अर्थः यः निर्दिष्टः वर्तते सः उपलक्षणमात्रः आधुनिकः वर्तते। स एव अर्थः धातोः वर्तते इति नास्ति। धातोः अनेकार्थाः भवन्ति इति भावः। समीचीनम्। अत्र अग्रे कथं रूपाणि भवन्ति लडादिषु तानि सर्वाणि अपि अग्रिमे पाठे वयं पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च
भुवादिप्रकरणस्यास्य अस्माकं क्रमे एषः 11शततमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।